परमात्मने नमः। नमः सर्वेभ्यः। चिन्तयन्तु, अहं नूतनयन्त्रं न्यू गैजेट् क्रीणामि इति चिन्तयन्तु। तत्र यस्यां पेटिकायां यन्त्रम् आगच्छति, अधः लघुपुस्तकं वर्तते, उपयोक्तॄणां संक्षिप्तग्रन्थः, यूसर्स् मैन्युअल् इति लघुपुस्तकं वर्तते। पुस्तके कथं यन्त्रस्य उपयोगं करणीयं, यन्त्रं कार्यं न करोति चेत् किं करणीयम् इत्यादयः विषयाः भवन्ति। साधारणतया पुस्तकं पठित्वा तदनन्तरमेव यन्त्रस्य उपयोगं करणीयं। किन्तु कति जनाः तथा कुर्वन्ति? सर्वे कुर्वन्ति वा? तथा कुर्वन्ति वा? अस्तु, बहवः अत्र सज्जनाः, किन्तु मत्सदृशाः प्रथमं यन्त्रस्य उपयोगं कुर्मः। किमपि भग्नं भवति चेत् पुस्तकं कुत्र क्षिप्तम् इति अन्वेषणं कुर्मः खलु? अस्माकं जीवनमपि, मानवजीवनमपि यन्त्रवत् भवति। अस्माकं जीवनस्य यूसर्स् मैन्युअल् किमस्ति? श्रीमद्भगवद्गीता अस्ति। तत्र अस्माकं शरीरस्य उपयोगं कथं करणीयं, वाक् प्रयोगं कथं करणीयं, मनसः चिन्तनं कथं करणीयम्, अस्माकं शरीरस्य आरोग्यार्थं, मानसिकविकासार्थं कानि कानि कार्याणि करणीयानि, कानि न करणीयानि, जीवने कष्टानि आपतन्ति चेत् तेषां निवारणं कथं करणीयं, यथा वयं स्वयमेव भग्नाः न भवामः इत्यादयः विषयाः भगवद्गीतायां सन्ति। तत्र भगवता उक्ता इति भगवद्गीता भवति। किमर्थं चेत् यूसर्स् मैन्युअल् तन्त्रज्ञः इत्युक्ते इंजिनियर्स्, ते लिखन्ति। भगवद्गीता भगवान् एव लिखितुं शक्नोति। किमर्थं चेत् मानवानां विषये एतत् सर्वम् अस्ति। यूसर्स् मैन्युअल्, भगवद्गीता उभयोः तोलनं कुर्मः चेत् भगवद्गीतायाः श्रेष्ठताम् इतोपि वयं ज्ञातुं शक्नुमः। तत्र भगवद्गीतायाः वैशिष्ट्यं तु अधिकमेव अस्ति, किन्तु मम मनसि षड् भेदाः स्फुरन्ति। तत् वदामि अधुना। प्रथमः विषयः, तत्र काल देश धर्म सर्वम् अतिरिच्य भवति भगवद्गीता। यूसर्स् मैन्युअल् चिन्तयन्तु, प्रायः यन्त्रस्य कालं किं भवति? 5 वर्षेभ्यः। आधुनिककाले तु वर्षद्वयं भवति चेदेव निष्कास्य नूतनं प्रेषयामः, तावदेव भवति। किन्तु भगवद्गीता कदा आरब्धा? कोऽपि जानाति? भगवद्गीतायाः आरम्भं तत्र महाभारते, तत्र युद्धसमये भगवद्गीता अस्ति, किन्तु तस्मादपि पूर्वमस्ति इति भगवता एव उक्तं। 4th अध्याये भगवान् वदति, अहं विवस्वते उक्तवान्, विवस्वान् मनवे उक्तवान्, मनुः इक्ष्वाकवे उक्तवान्, तदनन्तरं परम्परया एतत् आगता, एषा भगवद्गीता आगता इति भगवान् स्वयमेव वदति। अतः भगवद्गीतायाः आरम्भः कथं वयमेव न जानीमः, आदि एव नास्ति, तादृशम् अस्ति भगवद्गीतायाः ज्ञानम्। अनन्तरं देशविषये पश्यामः चेत् तत्र यन्त्रस्य प्रायः अमेरिकादेशे वोल्टेज् भिन्नं भवति, भारतदेशे भिन्न वोल्टेज् भवन्ति। उभयोः भिन्न यूसर्स् मैन्युअल् आवश्यकं। किन्तु भगवद्गीता केवलं भारतीयानां कृते वा, जपानीयानां कृते वा, चीनदेशीयानां कृते वा तथा नास्ति। सर्वेषां कृते, सर्वेषां मानवानां कृते भगवद्गीता भवति। अनन्तरं धर्मविषये वयं पश्यामः चेत् तत्र केचन चिन्तयन्ति केवलं सनातनधर्म अनुयायिनः एव, तेषां कृते एव भगवद्गीता इति। तथा नास्ति। कुत्रापि भगवद्गीतायां पठामः चेत् एषः एव भगवान्, एषः भगवान् नास्ति इति किमपि तथा न उक्तं। केवलं श्रद्धया कार्यं करोतु, तत्र ज्ञानमार्गः किं,
किं कर्मयोगः किं, भक्तिमार्गः किम्, एतेषां विषयाणामेव तत्र विवरणं भवति। किन्तु कुत्रापि भगवान् तत्तत् भगवान् नास्ति इति तथा किमपि नास्ति। अतः सर्वेषां कृते भवति, धर्मम् अतिरिच्य अपि भवति भगवद्गीता। द्वितीयः वेदः। तत्र यन्त्राणां भिन्नभिन्न माडल्स् भवन्ति। तत्र प्रत्येकं यन्त्रस्य तत्र भिन्न यूसर्स् मैन्युवल् भवन्ति। किन्तु मनुष्याणां वयं पश्यामः चेत् मनुष्याणामपि भिन्नभिन्न माडल्स् भवन्ति किल। तत्र प्रति मनुष्यः अस्ति चेत् तस्य सदृशम् अन्यः कोऽपि नास्ति। अतः प्रति मनुष्यः एव एकं नूतनं माडल् इति वक्तुं शक्नुमः। यतोहि एकस्मिन् कुटुम्बे एव पश्यामः चेत् भ्रातॄणां मध्ये एव पश्यतु, तत्र सौन्दर्यम्, औन्नत्यं, विद्या सर्वत्र तत्र भेदाः भवन्ति। अतः प्रति मनुष्यस्य कृते भगवता लिखितं भगवद्गीता सर्वेषां कृते तत्र अधुना अपि वयम् उपयोगं कर्तुं शक्नुमः। अनन्तरं तृतीयः भवति तत्र किमर्थं वयं यूसर्स् मैन्युवल् न पठामः? बहु जामिता भवति, रसमेव नास्ति। तत्र एतत् नुदतु, तस्य अंशं तत्र अस्ति, एतत् उद्घाटयतु, तादृशमेव भवति यूसर्स् मैन्युवल् मध्ये। किन्तु भगवद्गीतां पश्यामः चेत् तत्र किम् अस्ति, आरम्भे एव युद्धं भवति, कौरवाणां पाण्डवानां तत्र दृश्यं तादृशं सीन् सेटअप् तादृशं भगवता कृतम्। अनन्तरं तत्र शोकरसः भवति, अद्भुतरसः भवति, भीकररसः भवति। अनन्तरं 11 अध्याये तत्र भगवतः विश्वरूपदर्शनं भवति। तत्र बाहुबली चित्रवत् तत्र किं कृत्रिमज्ञानं AI उपयुज्य तत् सर्वं चिन्तयामः चेतेव बहु स्वारस्यं भवति भगवद्गीता। अस्तु, तर्हि चलच्चित्रम् इव अस्ति चेत् एकवारं पश्यामः, बहु सम्यक् अस्ति चेत् द्विवारं पश्यामः। किमर्थं वारं वारं भगवद्गीतायाः पारायणं करणीयम् इति भवन्तः प्रष्टुं शक्नुवन्ति। तदेव तत्र चतुर्थः विषयः भवति, भगवद्गीतायाः पठनं यदा कदापि वयं पठामः तत्र भिन्न अर्थाः स्फुरन्ति। प्रतिसमयं वयं पठामः चेत् भिन्न अर्थाः स्फुरन्ति। अनुभवेन एव तत् ज्ञातुं शक्नुमः। अस्माकं वासनानुगुणं, वासना इत्युक्ते पूर्वजन्मनि यत्किमपि अस्माभिः कृतं वासनानुगुणं, अनुष्ठानानुगुणं भिन्न अर्थाः स्फुरन्ति। अतः एव प्रतिदिनं भगवद्गीतायाः पारायणं कुर्वन्तु इति ज्येष्ठाः वदन्ति। अधुना पञ्चमविषयः खलु, पञ्चमभेदः तत्र किम् अस्ति इत्युक्ते तत्र अधुना एव वयं संस्कृतपठनम् आरम्भं कृतवन्तः खलु। तत्र मम नाम किं, भवतः नाम किं, तत्र एषा का, एतत् सर्वम् अधुना एव पठामः। किन्तु शास्त्राणि बहूनि सन्ति, सर्वमपि पठितुम् अस्मिन् जन्मनि समयः भवति वा? न, निश्चयेन न भवति एव। किन्तु भगवता उक्तम् अत्र गीता सुगीता कर्तव्या किमन्यै शास्त्रविस्तरैः। सर्वेषां शास्त्राणाम्, उपनिषदां, वेदानां सारभूता भवति भगवद्गीता। अतः वयं सर्वे तत्र अदीर्घमार्गं शार्ट्कट् एव इच्छामः खलु। अतः सर्वाणां शास्त्राणां स्थाने वयं तु भगवद्गीतां पठामः चेत् वेदान्तस्य अङ्गम् अस्ति। अतः तत् पठामः चेदेव पर्याप्तम् इति भगवान् एव उक्तवान्। तदस्ति पञ्चमः विषयः। अनन्तरं षष्ठः विषयः, अन्तिमविषयः अस्ति। तत्र आधुनिककाले वयं पश्यामः चेत् सर्वे दुःखिताः भवन्ति। लघुबालकमपि पृच्छामि चेत् कथमस्ति, निराशं प्राप्नुवन्ति। श्वः पाठशाला गन्तव्यं, गृहपाठं कर्तव्यम्, एतत् सर्वम् अस्ति। मातरं पृच्छामः, पाककार्यम् अधिकमस्ति। यत्र कुत्रापि प्रवासं गच्छन्ति, कथमस्ति, पुनः आगत्य वस्त्राणां प्रक्षालनं करणीयं। सर्वे निराशमेव अनुभवन्ति सर्वदा। तस्य अनन्तरं केचित् तु तत्र निराशेन तत्र किम् आत्महत्याविषये सर्वं चिन्तयन्ति। बालकाः अपि आधुनिककाले तादृशं कुर्वन्ति। किं कुर्वन्ति, तत्र मनोवैद्यस्य समीपे गच्छन्ति, धनं दास्यन्ति। मनोवैद्यः अपि कथां सर्वं श्रुत्वा धनं स्वीकरोति। कष्टं गच्छति वा? न, कदापि न गच्छति। केवलं वैद्यः धनिकः भवति, अस्माकं कष्टं तु तत्र एव तिष्ठति। किन्तु भगवद्गीता किम् अस्ति, अस्माकं
मानसिकचिकित्सार्थं तत्र विषयाः भवन्ति। तत्र सर्वदा वयं तत्र किम् अधुना थैंक्स गिविंग मध्ये 50% आफ् 60% आफ् इति शृण्मः चेत् धावामः खलु। किमर्थं चेत् सर्वे तत्र मूल्यं पश्यन्ति। एतत् भगवद्गीता तु 100% आफ्। तत्र मूल्यं विना मूल्यं वयं मानसिकचिकित्सां प्राप्तुं शक्नुमः। अतः तत्र एतत् भगवद्गीता तु निश्चयेन पारायणं करणीयमेव, अस्माभिः तत्र करणीयम्। अनन्तरं केवलम् एतत् स्वस्य स्वार्थाय इति न भवति। तत्र आरम्भे तु अस्माकं परिवर्तनाय वयं सर्वं कुर्मः। किन्तु चिन्तयन्तु, तत्र अस्माकं कुटुम्बे माता भगवद्गीता पारायणं कुर्वन्ति, तस्याः आचरणे एव किञ्चित् परिवर्तनम् आगच्छति। तां दृष्ट्वा तत्र कुटुम्बसदस्याः अपि किञ्चित् तत्र परस्पर सम्भाषणे सर्वत्र किञ्चित् प्रेम एतत् सर्वं ते योजयन्ति। अतः गृहे एव सुखम् आगच्छति। तत्र प्रतिगृहं तादृशं भवति चेत् समाजं कीदृशं भवति, इतोपि तत्र सुखमयं भवति। समाजं तादृशं भवति चेत् विश्वस्य चिन्तनं कुर्वन्तु। अद्यापि तत्र भूषणप्रयोगं, युद्धं तदेव वयं पश्यामः। अतः विश्वशान्तिम् अपि वयं साधयितुं शक्नुमः भगवद्गीता पारायणेन इति अहम् अत्र प्रमाणेन वक्तुम् इच्छामि। भवन्तः सर्वे भगवद्गीतां पठितुम् इच्छन्ति वा? के पठन्ति? पठन्ति वा? न पठति, उत्तमं। ये भगवद्गीतां पठन्ति ते सम्यक् पठन्तु, किञ्चित् अर्थसहितमपि पठन्तु। वयं सर्वे संस्कृतछात्राः, अतः वयं संस्कृतेन भगवद्गीतां पठामः। अन्यासु भाषासु मास्तु। अपि च अर्थसहितं यावत् शक्यं पठामः चेत् वरम्। ये इतः पूर्वं न पठितवन्तः, अद्य आरभ्य कृपया किञ्चित् प्रयत्नं कुर्वन्तु भगवद्गीतां पठितुं। येषां साहाय्यम् आवश्यकं, यत् किञ्चिदपि मम ज्ञानम् अस्ति, अहं साहाय्यं कर्तुम् अतीव उत्सुका अस्मि। अतः भगवद्गीता पठनं निश्चयेन अस्माभिः करणीयम्।